भेणाधरागोहकः उत्ग्राभम् च निग्राभम् च ब्रह्मदेवा अभिवृधन् अथा सपत्तानिन्द्राग्निवे विशोचेनान्यस्यताम् आशुशिषानो वृषभो न युद्धो घना घनः शोभणश्चर्षणीनाम् सङ्कन्दनो निमिष एकवीरः शतगोसेना अजयत्साकर्न्द्रः सङ्क्रन्दनेनानिमिषेण जिष्णुना जुत्कारेण दुष्यवनेन धुष्णुना तदिन्द्रेण जयत तत्सहध्वञ्जुधा नर इषुहस्तेन वृष्णा स इषुहस्तैः सरिषङ्गिभिर्वशीदग्धस्रष्टा सयुध इन्द्रो गणेन सगो दृष्टजुत्समपाबाहुषध्योद्धन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीय रथेन रक्षोहामित्रागो अपबाधमानः प्रभञ्जन् सेवा प्रवृणो दुभाजयन्नस्माकमेध्यविता रथानाम् गोत्रभिदम् गोविदम् वज्रबाहुम् जयन्तमज्म प्रवृणन्तमोजसा यमगो सजाता अनुवीरयध्वमिन्द्रगो सखायो नु सगोरभद्वम् बलविज्ञायस्थविरः प्रवीरः सहस्वानबाजी सहमान उक्र अभिवीरो अभिसत्ता सहो गाधीत्रमिन्द्रधमादिष्ठगोयो अभिगोत्राणि सहसा गाहमानो दायो वीरः शतमञ्जुरिन्द्रः दुश्यवनः प्रतनाषाढयुद्धोऽस्माकगोसेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणायज्ञः पुरयेतु सोमः देवसेनानामभिभञ्जतीनाम् जयन्तीनाम् मरुतो जन्पत्ये इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागोषद्धौक्रम् महामनसाम् भवनस्यवानाम् घोषो देवानाम् जयतामुदस्थात् अस्माकमिन्द्रः समृतेष्वस्माकम् जायिषमस्ताजयन्तु अस्माकम् वीरात्तरे भवन्तस्मानुदेवा अवताहवेषु उत्तर्षयमघवन्नाजुधाञ्जुत्सत्त्वनाम् माभकानाम् महागुंसि उत्कृत्रहनवाजिनाम् वाजिनाञ्जुत्रथानाम् जयतामेतु घोषः उपप्रेत जयता नरस्थिरावः सन्तु बाहवः इन्द्रो वः शर्म गच्छत्वना धृष्या यथा सथा अवधृष्टा परापतशरव्ये ब्रह्मसघोषिता गच्छामित्रान् प्रविशमैषाम् कञ्चनोच्छिषः वर्माणि ते ब्रह्मभिश्चादयाभिसामस्ता राजामृतेनाभिवस्ता पुरोर्परीयो मरिवस्ते अस्तु जयन्तम् त्वामनुभदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव इन्द्रो नस्तत्र वृत्राः विश्वाः शर्म यच्छतु प्राचीमनुप्रदिशम् प्रेहि वित्तानग्नेरग्ने पुरो अग्निर्भवेः विश्वाशादीत्यानो विभाह्योर्जन्नो धेत्विपदे चतुष्पदे रमध्वमग्निनानाकमुक्षगो हस्तेषु बिभ्रतः दिवः पृष्ठगो सवर्गत्वा विश्रादेवेभिरात्मम् पृथिव्या अहमुदन्तरिक्षमारुहमन्तरिक्षाद्दिवमारुहम् दिवो नाकस्य ज्योतिरगामहम् स्वपर्यन्तो नापेक्षन्तात्यागोरोहन्ति रोदसी यज्ञम् ये विश्वतो धारगुंसु विद्वागुंसो विते निरे अग्ने प्रेहि
प्रथमो देवयताम् चक्षुर्देवानामुतमर्त्यानाम् यक्षमाणा भृगभिः सजोषाः सुपर्यन्तो विदमानाः स्वस्ति नक्तोषासा समनसा विरूपे धापयेते शिशुमेकगोसवीची या वाक्षामारुक्मा अन्तर्विभाति देवाग्निन्धारयन्द्रविणोदाः अग्ने सहस्राक्षशतमूर्धम् छलन्ते प्राणाः सहस्रमपानाः सहस्रस्य राय ईशिषे तस्मै ते विधेम वाजाय स्वाहा सुपर्णोऽसि गरुत्मान् पृथिव्यागोऽसीद पृष्ठे पृथिव्याः सीदान्तरिक्षमापृणज्योतिषा दिवमुत्तभारतेजसा दिशौ ध्रुगोहा आजुह्वानः सुप्रतीकः पुरस्तादग्ने स्वाञ्जोनिमासीद साध्या अस्मिन् सदस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदता प्रेत्वो अग्ने दीदिः पुरो नोजस्रया सूर्याय विष्ठा वागोषश्वन्त उपयन्ति वाजाः विधेमते परमे जन्मन्नग्ने विधेमस्तोमैरवरे सदस्थे यस्माद्योनेरुदारिथाय जेतुम् वृत्ते हवीगुंषिजुहुरे समिध्ये तागोसवितर्परेण्यस्य चित्रावाहम् वृणे समतिम् विश्वजन्याम् यावस्य कण्वो अदुह प्रपीनागो सहस्रधा विधः सप्तजिह्वा सप्तधाम प्रियाणि सप्तहोत्राः सप्तधात्मा यजन्ति सप्तयोनिरापुरणस्वाहेन एरुञ्चान्यादृञ्चैतादृञ्च प्रतिदृञ्च विदश्च संविदश्च सफलाः शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिष्मागुश्च तपाश्चात्यगोहाः अर्धजिच्च सत्यजिच्च सेनजिच्च सुषेणश्चाञ्च मित्रश्च दूरे अमित्रश्च गणः ऋतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधारयः ये वृक्षास एतादृक्षास ऊषुणः सदृक्षासः प्रतिसदृक्षास एतना वितासश्च संवितासश्च न ऊतये सभरसो मरुतो यज्ञे अस्मिन् मरुतो नु वर्त्मानो जथेन्द्रम् दैवीर्विशो मरुतो नु वर्त्मान एवमिमम् यजमानम् दैवीश्च विशो मानुषेश्चानुवर्त्मानो भवन्तो जीमोतस्येव भवति प्रतीकम् यत्तर्मी याति समदामुपस्थे अनाविद्धया तनुवाजयत्पगो सत्त्वा वर्मणो महिमापि भर्तु धन्वनागा धन्वना जिञ्जयेम धन्वना तीव्राः समदो जयेम धनुःशत्रोरपकामम् कृणोति धन्वना सर्वाः प्रतिशो जयेम वक्ष्यन्ते वेदाकनेकन्ति कर्णम् प्रियगो सखाजम् वरिषस्वजाः योषे भशङ्के वितताधिधन्वम् ज्यायगो समने पारयन्ति ते आचरन्ति समने देव पुत्रम् विभृतामुपस्थे अपशत्रो न विद्यतागो संविधाने आर्ति इमे विस्फुरन्ति अमित्राणो मह्वीनाम् पिता बहुरस्य पुत्रश्चिश्चाकृणोति समभगत्या ऋषभिः सङ्काः पृतनाश्च सर्वाः पृष्ठे निनद्धो जयति प्रसूतः रथे तिष्ठन्न यति वाजिनः पुरो यत्र यत्र कामयते सुषारथि अभीषूणाम् महिमानम् वनायत मनः पश्चादनुयच्छन्ति रश्मयः
तीव्रान् घोषान् कृण्वते वृषभाणजोऽश्वार्थेभिः सावाजयन्तः अवक्रामन्तः प्रपदेरमित्रान् क्षणन्ति शत्रुघोरनपव्ययन्तः रथवाहनगोहविरस्य रामयत्रायुधन्निहितमस्य वर्मा तत्र रथमुपशक्मगोसदेम विश्वाः भजगोसमनस्य माना स्वादुषगोसनः पितरो भजोधाः कृच्छ्रेश्रितशक्तिदो गभीराः चित्रसेना इषुबला अमृद्धाः सतो वीरा उरवो व्रातसाः ब्राह्मणासः पितरः सोम्यासः शिवेनोद्यावा पृथिवी अनेहसा पोषाणः पातु दुरिता द्रुता वृथो रक्षा भाकिर्नो अघजगुंस ईशता सुपर्णम् वस्ते मृगो अस्यादन्तो गोभिः सन्नद्धा पतति प्रसूता यत्र नरः सञ्च विचत्रवन्ति तत्रास्मभ्यविषभः शर्म जगुंसन् ऋजेते परिवृङ्घिनाश्वा भवतु नस्तनोः सोमो अधिप्रवेतु नोदितिः शर्म यच्छतु आजङ्घन्ति सान्वेषाम् जघनागो उपजिघ्रते अश्वाजनि प्रजेतसोऽश्वान् समत्सु चोदया अहिरिवभोगैः पर्येति बाहुञ्ज्यायाहेतिम् परिबाधमानः हस्तघ्नो विश्वावजुनानि विद्वान् पुमान् पुमागो सम्परिपातु विश्वतः मनस्पते वेट्टङ्गो हि भूया अस्मत्सखा प्रतरणः सुवीरः गोभिः सन्नद्धा असि वेडयस्तास्थे जयतु जेत्पानि दिवः पृथिव्याः पर्योजोद्भृतम् वनस्पतिभ्यः पर्याभृतगोसः अपामोच्मानम् परिगोभिरावृतमिन्द्रस्य वज्रगो हविषार्थम् जया इन्द्रस्य वज्रो मरुतामनीकम् मित्रस्य गर्भो वरुणस्य नाभिः सेवान्नो हव्यदातिञ्जुषाणो देवरथ प्रतिहव्यागृभाय उपश्वासय पृथिवीमुदद्याम् पुरुत्राते मनताम् विष्ठितम् जगतो सदन्दुभे सजोरिन्द्रेण देवैर्दूराद्बीजो अपसेधजुत्रो आक्रन्दय बलमोजो न आधानिष्टनेः दुरिता बाधमानः अपप्रोधन्दुभे दुच्छुनागो इत इन्द्रस्य पुष्टिरसि पीडयस्व आमोरज प्रत्यावर्तयेमाः केतुमत्कुन्दुभिर्वावदीति समश्वपर्णाश्चरन्ति नो नरोऽस्माकमिन्द्ररथिनो जयन्तु यदक्रन्दः प्रथमम् जायमान उद्यम् समुद्रादुतवा पुरेषात् श्येनस्य भक्षा हरिणस्य बाहो उपस्तत्यम् महिजातन्ते अर्वन् यमेन दत्तम् धृतेन मायुनगिन्द्र एणम् प्रथमो अध्यतिष्ठतु गन्धर्वो अस्य रशनाम गृह्णात् सूरादश्वम् वसवो निरतिष्ठा असिजमो अस्यादित्या अर्वन्नसित्रितो गुह्येन व्रतेन असि सोमेन समया विवृक्त आहुस्ते त्रीणि दिवि बन्धानि त्रीणिताहर्तिविबन्धनानि त्रीण्यप्सु त्रीण्यन्तः समुद्रे कृतेम मे वरुणश्छन्त्य यत्राताहुः परमम् जनित्रम् इमा ते वाजिन्नवमार्जनानीमाशभानागोसनिपर्निधाना अत्रादे भद्रारशना अपश्यमृतस्य या अभिरक्षन्ति गोपाः आत्मानम् ते मनसा रातजानामवो दिवा पतयन्तम् पतङ्गम् शिरो अपश्यम् पथिभिः सुखेभिरेणभिर्जेहमानम् पतध्वी अत्रादे रूपमुत्तममपश्यम् जिगीषमाणमिषापदेवो यदा ते
अनुत्ता अनुभागमानदादित्रसिष्ठ ओषधीरजीगः अनुत्वारथ अनुमर्य अर्वन्ननुगावोऽनुभगः कनीनाम् अनुव्रातासस्तवसक्षमीजुरनुदेवामभिरे वीर्यन्ते हिरण्यशृङ्गो अस्य पादामनाजवा अमर इन्द्र आसीत् देवायुधस्य हविरत्यमाजनुजो अर्वन्तम् प्रथमो अध्यतिष्ठतो एर्मान्तासस्यलिकमध्यमासः सगोशोरणासो दिव्यासो अत्याः हंसा इव श्रेणिषो यतन्ते जदाक्षुषर्दिव्यमज्वमश्वाः तव शरीरम् पतयिष्मर्वन्तव चित्तम् भात इव ध्रुजीभानु तव शृङ्गाणि विष्ठिता पुरुत्रारण्येषु जिर्पुराणा चरन्ते उपप्रागाच्छसनम् वाच्यर्वादे भद्रे च मनसा दीप्यानः अजः पुरो निजते नाभिरस्यानुपश्चात् कवयोजन्ति उपप्रागात् परमम् यत्सधस्थमर्वागो अच्छापितरम् मातरम् च अद्या देवान् दुष्टतमोहितम् या अथास्ते दासुषे भार्याणि मानो मित्रो वरुणा अर्यमाजुरिन्द्र अर्भक्षा मरुतः परीक्षन् यत्वाजिनो देवजातस्य सप्तेः प्रवक्ष्यामो विदथे वीर्याणि यन्निर्निजारेक्नसा प्रावृतस्य रातिम् गृभीताम् मुखतो नयन्ति सुप्राङ्गजो मेम् यद्विश्वरूप इन्द्रापूष्णाः प्रियमप्येति पाथः पूष्णो भागो नीयते विश्वदेव्याः अभिप्रियम् यत्पुरोडाशमर्वतात्पृष्टेदेन गौसौ श्रवसाय चिन्वते यद्भविष्यमृतुषोपजानन्तर्मानुषाः पर्यस्पन्नयन्ति अत्रापोष्णः प्रथमो भाग एति यज्ञम् देवेभ्यः प्रतिवेदयन्नजः होताद्भर्यरावधा अग्निमिन्धोग्रावग्राभौत जग्गुस्तसुविप्राः तेन यज्ञेन स्वरम् कृतेन स्विष्टेन भक्षणा आपृणध्वम् योपव्रस्का उत येजोपवाहाश्च शालञ्जे अश्वयूपाय तक्षते ये चार्वते पचनको सम्भरन्तुतो तेषामभिगूर्न इन्दो उपप्रागात् समन्मेधाजिमन्मदेवानामाशा उपवेतपृष्ठः अन्वेनम् विप्रार्षयो वदन्ति देवानाम् पुष्टे च कुर्मासु बन्धुम् यत्वाजिनो दामसन्दानमर्वतो याशीरुषण्यारशनार्जुरस्य यत्वाघास्य प्रभृतमास्ये तृणको सर्वाता ते अपि देवेष्वस्तु यदश्वस्य क्रविशो भक्षिकाशयत्वा स्वरौ स्वधितो रिक्तमस्ति यद्धस्तयोश्यमितर्यन्नखेषु सर्वाता ते अपि देवेष्वस्तु यदो मध्यमुदरस्यापवाति आमस्य क्रविशो गन्धो अस्ति सकृतादच्छमितारः कृण्वन्तो तमेधगो श्रुतपाकम् वचन्तो यत्ते गात्रादग्निना पच्यमानादभिषोलन्निहतस्यावधामति आदध्वम् यामाश्रिषन्मातृणेषु देवेभ्यस्तदु रातमस्तु ये वाजिनम् परिपश्यन्ति भक्मञ्ज एमाहुः सुरभिर्निर्भरेति ये चाद्वतो मागुंसभिक्षामुपासत उतो तेषामभिगोर्निर्नन्वतु यन्नेक्षणम् मागुस्पटङ्गा पात्राणि ओष्मण्यापिधानाचरूणामङ्काः सोनाः परिभूषन्ति विक्रमणम् निषदनम् विवर्तनम् यच्च पट्पीशमर्वतः
यच्चपपौ यच्चघासं जघास सर्वाता ते अपि देवेष्वस्तु मात्वाग्न्यर्थनजित्मगन्धमोघाभ्राजन्तभिविक्तजग्धिः इष्टं वेतमभिगोर्तं वशकृतं तं देवासः प्रतिगृह्णन्त्यश्वम् यदश्वाजवास उपस्तृणन्त देवा संजाहिरण्यान्यस्मै सन्दानमर्वन्दं वट्पीशं प्रिया देवेश्वाजा भजन्ति यत्ते सा दे महसा शूकृतस्य पार्ष्णिया वाकशया वातुदोदा सृजयपता हविषाद्धरेश सर्वाता ते ब्रह्मणा सोदयामि चतुस्त्रिकाशत्वाजिनो देवबन्धार्वङ्ग्रेरश्वस्य स्वधितिः समेति अच्छित्रागात्रा वजुना कृणोत परस्पररनभस्याविशस्ता एकस्पष्टरश्वस्याविशस्तात्वाजन्तारा भवतस्तथतो याते गात्राणामृतुथा कृणोमि पाता पिण्डानां प्रजुहाम्यग्नौ मात्वा तव त्रिजात्मापि यन्तं मा स्वधितिस्तनुवातिष्ठिवत्ते माते गृद्धरवेशस्तातिहाजछित्रागात्राण्यसिना विथूका न वायुतन्मृथे नरिष्यसि देवा हरिते जुञ्जापृशते अभूतामुपास्थात्वाजी धुर्यासभस्य सुगव्यन्नावाजे स्वश्वेयम् पुंसः पुत्रागो हुत विश्वापुषगो रजम् अनागास्तन्नो अदितिः कृणोदक्षत्रन्नो अश्वो वनतागो हविष्मानो ॐ यत्र बाणा बाणा यत्र यत्र बाणाः सम्पदन्ति सम्पदन्ति बाणा यत्र यत्र बाणाः सम्पदन्ति बाणा बाणा संपदन्ति कुमारा कुमारा संपदन्ति बाणा बाणा संपदन्ति कुमारा सम्पदन्ति कुमाराः कुमाराः सम्पदन्ति सम्पदन्ति कुमारा विशिखा विशिखाः कुमाराः सम्पदन्ति सम्पदन्ति कुमारा विशिखाः सम्पदन्ति कुमारा विशिखा विशिखाः कुमाराः कुमारा विशिखा इवेव विशिखाः कुमाराः कुमार विशिखा इवा विशिखा विशिखा इव शिखा इति विशिखाः मान इन्द्र इन्द्र नस्तत्र तत्र न इन्द्र इन्द्र नस्तत्र तत्र वृत्रः वृत्रः तत्र नो नस्तत्र वृत्रः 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 तत्र तत्र वृत्रः विश्वाः विश्वाः वृत्रः तत्र तत्र वृत्रः विश्वाः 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 वृत्रः वृत्रः विश्वाः शर्म शर्म विश्वाः वृत्रः वृत्रः विश्वाः शर्म प्रहेते वृत्राः शर्म शर्म विश्वाः विश्वाः शर्म यच्छतु यच्छतु शर्म विश्वाः विश्वाः शर्म यच्छतु प्रहेते विश्वाः यच्छतु यच्छतु शर्म शर्म यच्छतु सर्वेति प्राजापत्येनैव यज्ञेन यजते कामप्रेणा मारमेव गच्छति एतस्य वै रूपेण पुरस्तात् प्राजापत्यमृषभं तु परं बहु पमालभते सर्वस्याप्त्यै सर्वमेव तेनाप्नोति योऽश्वमेधेन यजते हरिः ओम्।